ईश्वर परम कृष्ण सच्चिदानंद विग्रह अनादिरादि गोविंद सर्व कारण कारणम चिंतामणि प्रकर सत्म सुकल्प वृक्ष लक्षावृतेषु सुरभिरविपालयन्तम् लक्ष्मी सहस्रशत संभ्रम सेव्यमानां गोविन्दमादिपुरुषं तमहं भजामि वेणुं क्वनन्तमरविन्ददलायताक्षं वराव्रतं समसिताम्बुधसुन्दरङ्गाम् कन्दर्पकोटिकमनीयं शीर्षशोभं गोविन्दमादिपुरुषं तमहं भजामि आलोलचन्द्रकलसद्वनमाल्यवंशी रत्नाङ्गदं प्रणयकेलिकलाविलासां श्यामं त्रिभङ्गललितं नियतप्रकाशां गोविन्दमादिपुरुषं तमहं भजामि अङ्गानि यस्य सकलेन्द्रियवृत्तिमन्ति पश्यन्ति स्फटिकलयन्ति चिरं जगन्ति आनन्दचिन्मयसत्सुविग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतम् अनादिमनन्तरूपम् आद्यं पुराणपुरुषं नभयौवनं च वेदेषु दुर्लभमदुर्लभमात्मभक्तो गोविन्दमादिपुरुषं तमहं भजामि अन्तास्तकोटिशतवत्सरसम्प्रगम्यो वायोरतापि मनसो मुनिपुङ्गवानां सोऽप्यस्ति यत्र परसिम्यविचिन्त्य तत्त्वे गोविन्दमादिपुरुषं तमहं भजामि एकोऽप्यसौ रचयितुं जगदण्डकोटि यशतिरस्ति जगदण्डचयाय दन्ता अण्डान्तरस्थपरमाणुचेऽन्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभावितदेहो मनुजस्तथैव सम्प्राप्य रूपमहिमा सुनयानभूष सुप्तयमेव निगम प्रतितेषु भन्ति गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मयरसा प्रतिभाविताभिस्तादेव निजरूपतया कलाभि गोलोक एव निवसत्य किलात्मभूतो गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनचुरित भक्तिविलोचनेन सन्ताः सदैव हृदयेषु विलोकयन्ते यमश्यामसुन्दरं चिन्तयन्गुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिषु कलानियमेन तिष्ठान् नानावतारमकरोद्भुवनेषु किन्तु कृष्णः स्वयं स्वभुवत्तरमापुमान्यो गोविन्दमादिपुरुषं तमहं भजामि माया हि यस्य जगदण्डशतानि सूते त्रैगुण्य तद्विषयेदवितायमानां सत्त्वावलम्बि परसत्त्वविशुद्धसत्त्वं गोविन्दमादिपुरुषं तमहं भजामि आनन्दचिन्मरसात्मतया मनस्सु यः प्राणिनां प्रतिफलं समतामुपेत्य लीलायितेन भुवनानि जयत्यजस्रं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि जदामृतले च तस्य देवी महेशनदामच्युतेषु तेषु एते प्रभावनिचया वेदाश्रयेण गोविन्दमादिपुरुषं तमहं भजामि सृष्टि स्थिति प्रलय साधन शक्तिरेखा
चारेव यस्य भुवनानि बिभर्ति दुर्गा इच्छानुरूपमपि यस्य च चेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा दधिर्कार विशेषयोगात् सञ्जायते नहि ततः कृतगस्ति हेतो यः शम्भुतामपि तथा समुपैति कार्यात् गोविन्दमादिपुरुषं तमहं भजामि दीपाक्षिरेव हि दशान्तरमभ्युपेत्य दीपायते मृतहेतुसमानधर्मा यस्तादृगेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि यः कारणानौ जले भजति स्म योगा निद्रामनन्तजगदण्डसरोमकूप आधारशक्ति अवलम्ब्य परं सुमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यस्य कनेश्य चित्तकालमतावलम्ब्य जीवन्ति लोमविलजा जगदण्डनाथा विष्णुर्महान्तयस्य कलाविशेष गोविन्दमादिपुरुषं तमहं भजामि भास्वान्यथा सकलेषु निजेषु तेज श्रियं कियत् प्रकटयत्यपि तद्वदत्र ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपल्लवयुगं विनिधाय कुम्भ द्वन्द्वे प्रणामसमये सगनादिराज विघ्नानि हन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि अग्निर्महि गगनमम्बुमरुद्दिशश्च कालस्तथात्ममनसीति जगत्त्रयानि यस्मात् भवन्ति विभवन्ति विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि धर्मोत्तपापचक्षुरेश सविता सकलग्रहाणा राजा समस्तसुरमूर्तिरशेष तेज यस्संज्ञया भवति संवृतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि धर्मोत्तपापनिचयाशुतेस्तपांसि ब्रह्माडिकीते पदगावदयश्च जीवा यत्र मातर्वा प्रकटप्रभावा गोविन्दमादिपुरुषं तमहं भजामि यस्तत्त्वेन्द्रमतवेन्द्रमहोस्वकर्मा बन्धानुरूपफलभाजनमातनोति कर्माणि निर्दहति किन्तु च भक्तिगाजा गोविन्दमादिपुरुषं तमहं भजामि यं क्रोधकामसहजा प्रणयादिभीति वात्सल्यमोहगुरुगौरवसेव्यभावै सञ्चिन्त्य तस्य च दिशिं तन्माकुरेते गोविन्दमादिपुरुषं तमहं भजामि श्रेय कान्त कान्त्र परमपुरुष कल्पतरहो द्रुमा भूमेश्चिन्तामणि गणमणितोऽयममृतम् कथा गानं नाट्यं गमनपि वंशी प्रियसखी चितानन्दं ज्योति परमपि तदा स्वाद्यमपि च शयस्राशिराब्देशवती सुरवीरश्च स्मः निवेशाध्याख्यो वा व्रजति नहि यत्र प्रसमयः भजे क्षेत्रदीपं ताम्यः गोलोकमित्ययं विदन्तश्च सन्तशिरविलचारा कतिपये। Hare Krishna. Thank you.